भगवद्गीता अष्टादशोऽध्याय 61, 62, 63 and 64. ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया. ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया. तमेव शरणं गच्छ सर्वभावेन भारत. तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्. तमेव शरणं गच्छ सर्वभावेन भारत. तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्. इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया. विमृश्यैतदशेषेण यथेच्छसि तथा कुरु. इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया. विमृश्यैतदशेषेण यथेच्छसि तथा कुरु. सर्वगुह्यतमं भूय शृणु मे परमं वचः. इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्. सर्वगुह्यतमं भूयः शृणु मे परमं वचः. इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्. ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया. तमेव शरणं गच्छ सर्वभावेन भारत. तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्. इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया. विमृश्येतदशेषेण यथेच्छसि तथा कुरु. सर्वगुह्यतमं भूयः शृणु मे परमं वचः. इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्. भगवद्गीता अष्टादशोऽध्याय 65, 66, 67, 68. मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु. मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे. मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु. मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज. अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज. अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः. इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति. इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति. य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः. य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः. मन्मना भव
मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः।